ॐ श्री विष्णवे नमः। श्रीविष्णुस्तोत्रम्। नमस्ते पुण्डरीकाक्ष सर्वज्ञातित्रिविक्रम त्रिगुणातीत सर्वेश विश्वस्यात्मन्नमोऽस्तु ते। त्वं यज्ञस्त्वं वषट्कारस्त्वमोङ्कार क्रतुर्हविः त्वमेव सर्वदेवानां पिता माता च केशव। अग्ने हिरण्यगर्भस्त्वं भूतस्य समवर्तत त्वमेवैकपतिरसि पुरुषस्त्वं हिरण्मयः। पृथिवीं द्यामिमां देव त्वमेव धृतवानसि आत्मदः फलदो यश्च स्यादेवं जगदीश्वर। अवाप्तं तच्च त्रिदशे प्रकाशं जगतां पते अमृतं चैव मृत्युश्च छाया तव सनातन। तस्मै देवाय भवते विधेम हविषा वयं हेमवन्त इमे यस्य समुद्भूता हिरण्मया। समुद्रारसनायस्य वाहस्तस्यैव केशव। इमा दिश प्रतिदिशो वायुर्यस्य तवाव्यय। तस्मै देवाय भवते विधेम हविषा वयं येन त्वया समारूढा पृथिवी विदता पुनः। स्वर्लोकस्तम्भितो येन त्वया ब्रह्मन्महेश्वर। त्वमन्तरिक्षे रजसो वसाना सर्वगोऽव्यय। तस्मै देवाय भवते विधेम हविषा वयं। यं क्रदंसि राजमाने तप्तभासे गुणान्विता।